प्रियमित्राणि नमो नमः। अष्टमवर्गस्य रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं प्रथमपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति सुभाषितानि इति। पाठस्य प्रथमे भागे अस्माभिः श्लोकद्वयम् अधीतम्। अस्मिन् भागे अग्रे पठामः। अधुना तृतीयं सुभाषितं पश्यन्तु। लुब्धस्य नश्यति यशः पिशुनस्य मैत्री नष्टक्रियस्य कुलमर्थपरस्य धर्मः विद्याफलं व्यसनिनः कृपणस्य सौख्यं राज्यं प्रमत्तसचिवस्य नराधिपस्य। इदानीम् अस्य पदच्छेदं पश्यन्तु। लुब्धस्य नश्यति यशः पिशुनस्य मैत्री नष्टक्रियस्य कुलम् अर्थपरस्य धर्मः विद्याफलं व्यसनिनः कृपणस्य सौख्यं राज्यं प्रमत्तसचिवस्य नर अधिपस्य इति। अधुना अन्वयं कुर्मः। लुब्धस्य यशः नश्यति, पिशुनस्य मैत्री नश्यति, नष्टक्रियस्य कुलं नश्यति, अर्थपरस्य धर्मः नश्यति, व्यसनिनः विद्याफलं नश्यति, कृपणस्य सौख्यं नश्यति, प्रमत्तसचिवस्य नराधिपस्य राज्यं नश्यति। अधुना शब्दार्थान् पश्यन्तु। लुब्धस्य इत्यत्र लुब्ध इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। लोभीजनस्य इत्यर्थः। यशः इत्यत्र यशस् इति सकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रसिद्धिः अथवा कीर्तिः इत्यर्थः। पिशुनस्य इत्यत्र पिशुन इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। द्विजिह्वस्य कर्णेजपस्य इत्यर्थः। चुगलखोर की इति हिन्द्यर्थः। मैत्री इत्यत्र मैत्री इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। मित्रता इत्यर्थः। नष्टक्रियस्य इत्यत्र नष्टक्रिय इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं वर्तते। कुकर्मिणः अथवा दुराचारिणः इत्यर्थः। कुलम् इत्यत्र कुल इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। वंशः अथवा परिवारः इत्यर्थः। अर्थपरस्य इत्यत्र अर्थपर इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। अर्थात् धनलोलुपस्य इत्यर्थः। धर्मः इत्यत्र धर्म इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अर्थात् कर्तव्यं स्वभावः इत्यर्थः। व्यसनिनः इत्यत्र व्यसनिन् इति नकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। दुष्ट अभ्यासयुक्तस्य इत्यर्थः। विद्याफलम् इत्यत्र विद्याफल इति अकारान्तनपुंसकलिङ्गशब्दः
प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विद्यायाः परिणामः अथवा ज्ञानं नश्यति। कृपणस्य इत्यत्र कृपण इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् क्षुद्रस्य अथवा कंजूस का इति हिन्द्यर्थः। सौख्यम् इत्यत्र सौख्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, सुखम् इत्यर्थः। प्रमत्तसचिवस्य इत्यत्र प्रमत्तसचिव इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च वर्तते, अर्थात् विवेकहीनसचिवेन युक्तस्य इत्यर्थः। नराधिपस्य इत्यत्र नराधिप इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, नृपस्य इति। राज्यम् इत्यत्र राज्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् देशः राष्ट्रं वा नश्यति इत्यत्र नश् इति धातुः लट् लकारः प्रथमपुरुषः एकवचनं च अस्ति, नष्टं भवति इति अस्य अर्थः भवति। इदानीम् अस्य पद्यस्य भावम् अवगच्छामः। किं नश्यति? यशः नश्यति। कस्य यशः नश्यति? लुब्धस्य यशः नश्यति। का नश्यति? मैत्री नश्यति। कस्य मैत्री नश्यति? पिशुनस्य मैत्री नश्यति। कस्य कुलं नश्यति? नष्टक्रियस्य कुलं नश्यति। कस्य धर्मः नश्यति? अर्थपरस्य धर्मः नश्यति। कस्य विद्याफलं नश्यति? व्यसनिनः विद्याफलं नश्यति। कृपणस्य किं नश्यति? कृपणस्य सौख्यं नश्यति। कस्य सौख्यं नश्यति? कृपणस्य सौख्यं नश्यति। नराधिपस्य किं नश्यति? नराधिपस्य राज्यं नश्यति। कस्य राज्यं नश्यति? प्रमत्तसचिवस्य नराधिपस्य राज्यं नश्यति। अधुना श्लोकस्य भावार्थं पश्यन्तु। लोभयुक्तस्य मानवस्य कीर्तिः नश्यति। रहस्यभेदिनः मित्रस्य मित्रता नश्यति। तथैव यः अकृत्यं करोति तस्य कुलं नश्यति। यः केवलं धनस्य विषये एव चिन्तयति तस्य धर्मः नश्यति। दुष्ट अभ्यासयुक्तस्य मानवस्य विद्या नश्यति। कृपणस्य सुखं नश्यति। यस्य नृपस्य मन्त्रिणः अर्थात् सचिवाः विवेकहीनाः भवन्ति तस्य नृपस्य राज्यं नश्यति। इदानीं हिन्द्यर्थं पश्यामः। लोभी का यश, चुगली करने वाले की मित्रता, कुकृत्य करने वाले का कुल, सर्वदा धन की लालसा रखने वाले का धर्म, बुरी आदतों वाले की विद्या, कंजूस का सुख तथा विवेकहीन मंत्री वाले राजा का राज्य नष्ट हो जाता है। श्लोकस्य आंग्लार्थम एवं वर्तते। A greedy person loses fame. A rumor monger loses friendship. A wicked doer loses family. A person behind money loses dharma, meaning he strays from the path of dharma. A person with bad habits loses the fruits of education. A miser loses comfort. A king with bad minister loses his kingdom.
इदानीं चतुर्थं सुभाषितं पठामः। पीत्वा रसं तु कटुकं मधुरं समानं माधुर्यमेव जनयेन्मधुमक्षिकासौ सन्तस्तथैव समसज्जनदुर्जनानां श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति। आदौ अस्य श्लोकस्य पदच्छेदं पश्यन्तु। पीत्वा रसं तु कटुकं मधुरं समानं माधुर्यम् एव जनयेत् मधुमक्षिका असौ सन्तः तथा एव समसज्जनदुर्जनानां श्रुत्वा वचः मधुरसूक्तरसं सृजन्ति। अधुना श्लोकस्य अन्वयं कुर्मः। असौ मधुमक्षिका तु मधुरं कटुकं रसं पीत्वा समानं माधुर्यम् एव जनयेत् तथा एव सन्तः समसज्जनदुर्जनानां वचः श्रुत्वा मधुरसूक्तरसं सृजन्ति। इदानीं श्लोकस्य शब्दार्थान् पश्यामः। असौ इति पदम् अदस् इति सकारान्तसर्वनामशब्दस्य स्त्रीलिङ्गे प्रथमा विभक्तिः एकवचनम् अस्ति। एषा इत्यर्थः। मधुमक्षिका इत्यत्र मधुमक्षिका इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मधुमक्षिका इत्यर्थः। मधुमक्खी इति हिन्द्यर्थः। तु इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। समानम् इत्यत्र समान इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। समानरूपेण इत्यर्थः। मधुरम् इत्यत्र मधुर इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् मधुररसम्। कटुकम् इत्यत्र कटुक इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कटुरसम्। रसम् इत्यत्र रस इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् रसं। यथा मधुर कटु कषाय लवणादि। पीत्वा अस्मिन् पदे पा धातुः क्त्वा प्रत्ययः अस्ति। अस्य अर्थः भवति पानं कृत्वा इति। माधुर्यम् इत्यत्र माधुर्य इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् मधुरताम्। एव इति अव्ययपदम् अस्ति। हि इत्यर्थः। अस्मिन् श्लोके असौ इति पदं मधुमक्षिका इति पदस्य विशेषणम् अस्ति। मधुमक्षिका च विशेष्यपदं वर्तते। जनयेत् इति क्रियापदम् अत्र जनधातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उत्पद्येत् इत्यर्थः। निर्माणं कुर्यात्। तथैव इत्यत्र तथा एव इति विच्छेदः। एते अव्ययपदे स्तः तेन एव प्रकारेण इति भावार्थः।
सन्तः इत्यत्र सत् इति तकारान्तशब्दस्य पुल्लिङ्गे प्रथमा विभक्तिः बहुवचनम् अस्ति। साधुजनाः इत्यर्थः। समसज्जनदुर्जनानाम् इत्यत्र समसज्जनदुर्जन इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। सज्जनानां दुर्जनानां च समानम् इत्यर्थः। वचः इत्यत्र वचस् इति सकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अर्थात् वचनं, कथनं, शब्दं वा। श्रुत्वा इति पदे श्रु धातुः कृत्वा प्रत्ययः अस्ति। आकर्ण्य अथवा श्रवणं कृत्वा इत्यर्थः। मधुरसूक्तरसम् इत्यत्र मधुरसूक्तरस इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते। सुभाषितरूपं मधुररसम् इत्यर्थः। सृजन्ति इत्यत्र सृज धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। निर्मान्ति अथवा उत्पादयन्ति इत्यर्थः। अस्मिन् श्लोके मधुरं कटुकं च इति पदद्वयमपि रसम् इति पदस्य विशेषणपदम् अस्ति। रसम् इति च विशेष्यपदं वर्तते। अधुना प्रश्नोत्तराणां माध्यमेन अस्य श्लोकस्य भावम् अवगच्छामः। पिबति अर्थात् पानं करोति। का पिबति? मधुमक्षिका पिबति। मधुमक्षिका किं पिबति? मधुमक्षिका रसं पिबति। मधुमक्षिका कीदृशं रसं पिबति? मधुमक्षिका कटुकं मधुरं च रसं पिबति। कटुकं मधुरं रसं पीत्वा मधुमक्षिका किं जनयति? कटुकं मधुरं रसं पीत्वा मधुमक्षिका माधुर्यं जनयति। असौ इति पदं कस्य पदस्य विशेषणम् अस्ति? मधुमक्षिका इति पदस्य विशेषणम् अस्ति। के वचः शृण्वन्ति? सन्तः वचः शृण्वन्ति। सन्तः केषां वचः शृण्वन्ति? सन्तः सज्जनानां दुर्जनानां च वचः शृण्वन्ति। सन्तः इति पदे मूलशब्दः कः अस्ति? सन्तः इति पदे मूलशब्दः सत् इति अस्ति। सन्तः वचः श्रुत्वा किं कुर्वन्ति? सन्तः वचः श्रुत्वा मधुरसूक्तरसं सृजन्ति। सृजन्ति इति पदे कः धातुः अस्ति? सृजन्ति इति पदे सृज इति धातुः अस्ति। अधुना अस्य श्लोकस्य भावार्थं पश्यामः। यथा मधुमक्षिका कटुकं मधुरं च रसं पीत्वा माधुर्यम् अर्थात् मधुः एव निर्माति, तथैव सन्ताः सज्जनानां दुर्जनानां च वचनं श्रुत्वा मधुरवचनम् एव वदन्ति। इदानीं हिन्द्यर्थं पश्यन्तु। जिस प्रकार मधुमक्खी कड़वे व मीठे रस को पीकर मीठे शहद का ही उत्पादन करती है, उसी प्रकार संतजन सज्जनों व दुर्जनों की बातें सुनकर मीठी वाणी ही बोलते हैं। श्लोकस्य आंग्लार्थं पश्यन्तु। A honeybee collects nectar from flowers both bitter and sweet and turns it into sweet honey. Similarly, the noble persons listen to the words of both wicked and good, but only speak the words of noble intentions.
अधुना पञ्चमं सुभाषितं पश्यामः। महतां प्रकृतिः सैव वर्धितानां परैरपि न जहाति निजं भावम् संख्यासु लाकृतिर्यथा। अस्य पदच्छेदं कुर्मः। महतां प्रकृतिः सा एव वर्धितानां परैः अपि न जहाति निजं भावं संख्यासु लाकृतिः यथा। इदानीं श्लोकस्य अन्वयं पश्यन्तु। परैः वर्धितानाम् अपि महतां प्रकृतिः सा एव भवति यथा संख्यासु लाकृतिः निजं भावं न जहाति। अधुना श्लोकस्य शब्दार्थान् पश्यामः। परैः इत्यत्र पर इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति। अन्यैः जनैः इति अस्य अर्थः भवति। वर्धितानाम् इत्यत्र वृद्ध इति धातुः कृता प्रत्ययः अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। प्रशंसितानाम् इत्यर्थः अपि इति अव्ययपदं वर्तते। भी इति हिन्द्यर्थं बोधयति। महताम् इत्यत्र महत् इति तकारान्तशब्दः पुल्लिङ्गं षष्ठी विभक्तिः बहुवचनं च वर्तते। श्रेष्ठजनानां प्रकृतिः इत्यत्र प्रकृति इति इकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् स्वभावः। सा इत्यत्र तद् इति दकारान्तसर्वनाम स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रकृतिः तथा एव भवति इति भावः। एव इति निश्चयार्थबोधकम् अव्ययपदम्। यथा इति अव्ययपदम्। इव इत्यर्थः जैसे इति हिन्द्यर्थः भवति। संख्यासु इत्यत्र संख्या इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः बहुवचनं वर्तते, अर्थात् अंकेषु इत्यर्थः। लाकृतिः इत्यत्र लाकृति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नवसंख्या इति। निजम् इत्यत्र निज इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, स्वकीयम् इत्यर्थः। भावम् इत्यत्र भाव इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, स्वभावम् इत्यर्थः। न इति अव्ययपदम् नहि इत्यर्थः। जहाति इति क्रियापदे हा धातुः लट्लकारः प्रथमपुरुषः एकवचनं च अस्ति। त्यजति इत्यर्थः। लाकृतिः इति पदस्य प्रयोगः श्रीकृष्णाय अपि क्रियते। अत्र तु नवसंख्या इत्येव अर्थः भवति। अस्मिन् श्लोके वर्धितानाम् इति पदं महताम् इति पदस्य विशेषणपदम् अस्ति। महतां च विशेष्यपदं वर्तते। इदानीम्
अस्य पद्यस्य भावम् अवगच्छामः। जहाति अर्थात् त्यजति। का न जहाति, लाकृतिः न जहाति। लाकृतिः किं न जहाति, लाकृतिः भावं न जहाति। लाकृतिः कं भावं न जहाति, लाकृतिः निजं भावं न जहाति। लाकृतिः कासु निजं भावं न जहाति, लाकृतिः संख्यासु निजं भावं न जहाति। श्लोके प्रकृतिः इति पदस्य कः अभिप्रायः? प्रकृतिः अर्थात् स्वभावः इति अभिप्रायः। केषां प्रकृतिः निजं भावं न जहाति, महतां प्रकृतिः निजं भावं न जहाति। कीदृशानां महतां प्रकृतिः निजं भावं न जहाति? वर्धितानां महतां प्रकृतिः निजं भावं न जहाति। वर्धितानाम् इति पदं कस्य पदस्य विशेषणम् अस्ति? वर्धितानाम् इति पदं महताम् इति पदस्य विशेषणम् अस्ति। कैः वर्धितानां महतां प्रकृतिः निजं भावं न जहाति, परैः वर्धितानाम् अपि महतां प्रकृतिः निजं भावं न जहाति। संख्यासु का निजं भावं न जहाति? संख्यासु लाकृतिः निजं भावं न जहाति। अधुना अस्य श्लोकस्य भावार्थं पश्यामः। अन्यैः जनैः प्रशंसिताः अपि महापुरुषाः स्वसरलस्वभावं न त्यजन्ति। यथा 9 इति अङ्कः स्वस्य आकृतिः कदापि न त्यजति। 9 संख्या अन्यैः अङ्कैः गुणिता चेदपि गुणलब्धेः अङ्कानां योगः 9 एव भवति। इदानीं हिन्द्यर्थं पश्यन्तु। दूसरों के द्वारा प्रशंसित होने पर भी महापुरुषों का स्वभाव उसी प्रकार नहीं बदलता जिस प्रकार 9 अंक अपना स्वभाव नहीं छोड़ता। अन्य अंकों से 9 का गुणन करने पर जो गुणलब्धि मिलती है, उसके अंकों को जोड़ने से फिर से 9 ही प्राप्त होता है। अस्य आंग्लार्थं पश्यामः। The number 9, when multiplied by other numbers, does not lose its characteristics, meaning sum of the digits of 9 or its multiples remain 9 only. For example, 2 into 9 is 18, 1 plus 8 is 9. 4 into 9 is 36, 3 plus 6 is 9, etc. Similarly, great men never change their characteristics under any situation. अग्रिमं सुभाषितं पठामः। स्त्रियां रोचमानायां सर्वं तद्रोचते कुलं तस्यां त्वरोचमानायां सर्वमेव न रोचते। आदौ अस्य पदच्छेदं कुर्मः। स्त्रियां रोचमानायां सर्वं तत् रोचते कुलं तस्यां तु अरोचमानायां सर्वं एव न रोचते इति। अधुना अस्य श्लोकस्य अन्वयं पश्यामः।
स्त्रियां रोचमानायां तत्सर्वं कुलं रोचते, तस्याम् अरोचमानायां तु सर्वम् एव न रोचते। इदानीम् अस्य श्लोकस्य शब्दार्थान् पश्यन्तु। स्त्रियाम् इत्यत्र स्त्री इति ईकारान्त स्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। महिलायाम् इत्यर्थः। रोचमानायाम् इत्यत्र रोचमाना इति आकारान्त स्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। प्रसन्नायाम् इत्यर्थः। तत् इत्यत्र तद् इति दकारान्त सर्वनाम नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वह इति हिन्द्यर्थः, अर्थात् कुटुम्बः अथवा कुलम्। सर्वम् इत्यत्र सर्व इति अकारान्त सर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनं च वर्तते। सम्पूर्णम् अथवा सकलम् इत्यर्थः। कुलम् इत्यत्र कुल इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। परिवारः अथवा कुटुम्बः इत्यर्थः। रोचते इत्यत्र रुच् इति आत्मनेपदी धातुः लट्लकारः प्रथमपुरुषः एकवचनं च वर्तते। शोभते अथवा शोभां प्राप्नोति इति। अस्मिन् श्लोके रोचमानायाम् अरोचमानायाम् इति पदद्वयमपि स्त्रियाम् इति पदस्य विशेषणपदं भवति। स्त्रियां च विशेष्यपदम् अस्ति। तस्याम् इत्यत्र तद् इति दकारान्तसर्वनामशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् स्त्रियाम् इत्यर्थः। अरोचमानायाम् इत्यत्र अरोचमाना इति आकारान्त स्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अप्रसन्नायाम् इति। तु इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। इदानीं भावार्थं पश्यामः। किं रोचते? सर्वं कुलं रोचते। सर्वं कुलं कदा रोचते? रोचमानायां सर्वं कुलं रोचते। कस्यां रोचमानायां सर्वं कुलं रोचते? स्त्रियां रोचमानायां सर्वं कुलं रोचते। कुलं कदा न रोचते? स्त्रियाम् अरोचमानायां कुलं न रोचते। रोचमानायाम् इति पदस्य कः अर्थः? शोभमानायाम् इति अर्थः भवति। अधुना श्लोकस्य भावार्थं पश्यामः। महिला यदि प्रसन्ना भवति तर्हि सम्पूर्णं कुलम् आनन्दितं भवति, परन्तु यदि महिला दुःखिता भवति तर्हि सर्वं गृहम् अरोचकं भवति। इदानीं हिन्द्यर्थं पश्यन्तु। स्त्री के प्रसन्न होने पर सारा परिवार प्रसन्न रहता है और स्त्री के दुखी होने पर सारा परिवार अप्रसन्न अथवा दुखी रहता है। अधुना अस्य आङ्ग्लार्थं पश्यामः। When the woman of the house is pleased, the entire clan remains happy. If she is displeased, the entire family remains unhappy. मित्राणि, एतावता अस्माभिः प्रथमः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।